श्रीविष्णुसहस्रनामस्तोत्रम् ॐ विश्वं विष्णुऋषिकेशा सर्वात्मा सर्वभावनः सर्वगः शर्वरीनाथो भूतक्रामाशयाशयः अनादिनिधनो देवा सर्वज्ञः सर्वसम्भवः सर्वव्यापी जगद्धाता सर्वशक्तिधरो नगः जगद्बीजं जगत्स्रष्टा जगदीशो जगत्पतिः जगद्गुरुर्जगन्नाथो जगद्धाता जगन्मयः सर्वाकृतिधरः सर्वविश्वरूपी जनार्दनः अजन्म शाश्वतो नित्यो विश्वाधारो विभुप्रभुः बहुरूपैकरूपश्च सर्वरूपधरो हरः कालाग्निप्रभवो वायु प्रलयान्तकरोक्षयः महार्णवो महामेघो जलबुद्बुदसम्भवः संस्कृतविकृतो मत्स्यो महामत्स्यस्तिमिङ्गलः अनन्तो वासुकीशेषो वराहोदरनिधरः पयक्षीरविवेकाढ्यो हंसो हैमगिरिस्थितः हयग्रीवो विशालाक्षो हयकर्णो हयाकृतिः मन्थनो रत्नहारी च कूर्मोदरधराधरः विनिद्रो निद्रितो नन्दी सुनन्दो नन्दनप्रियः नाभिनालमृणाली च स्वयंभूश्चतुराननः प्रजापतिपरो दक्ष सृष्टिकर्ता प्रजाकरः मरीचिकश्चपो दक्ष सुरासुरगुरुकविः वामनो वाममार्गी च वामकर्मा बृहद्वपुः त्रैलोक्यक्रमणो दीपो बलियज्ञविनाशनः यज्ञहर्ता यज्ञकर्ता यज्ञेशो यज्ञभुग्विभुः सहस्रांशुर्भगो भानुर्विवस्वार्णविरंशुमान् तिग्मतेजश्चल्पतेजा कर्मसाक्षी मनुर्यमः देवराजसुरपतिर्दानवारी शचीपतिः अग्निर्वायुसखो वह्निर्वरुणो यादसम्पतिः नैरतो नादनो नादी रक्षयक्षो धनाधिपः कुबेरो वित्तवाग्वेगो वसुपालो विलासकृत् अमृतश्रवणः सोमपानकरसुधिः सर्वेशजीकर श्रीमान् निशाकर दिवाकर विशारीर्विषहर्ता च विषकण्ठधरो गिरिः नीलकण्ठो ऋषिरुद्रो भालचन्द्रो हिमापतिः शिवः शान्तो वशीवीरो ध्यानिमानी च मानदः कृमिकीटो मृगव्याधो मृगहा मृगलाञ्छनः बटुको भैरवो बालकपाली दण्डविग्रहः श्मशानवासी मांसाशी दुष्टनाशी वरान्तकृत् योगिनी त्रासको योगी ध्यानस्थो ध्यानवासनः सेनानी सैन्यदस्कन्दो महाकालो गणाधिपः आदिदेवो गणपतिर्विघ्नः विघ्ननाशनः रिद्धिसिद्धिप्रदोदन्ति भालचन्द्रो गजाननः नृसिंह उग्रदंष्ट्रश्च नखिदानवनाशकृत् प्रह्लादपोषकर्ता च सर्वदैत्यजनेश्वरः शलभः साक्षरः साक्षी कल्पद्रुमविकल्पकः हेमदो हेमभागी च हिमकर्ता हिमाचलः भूधरो भूमिदो मेरु कैलासशिखरो गिरिः लोकालोकान्तरो लोके विलोके भुवनेश्वरः दिक्पालो दिक्पतिर्दिव्यो दिव्यकायो जितेन्द्रियः विरूपो रूपवानाग्रि नृत्यगीतविशारदः हा हा हुश्चित्ररतो देवर्षिनारदसखा विश्वे देवा साध्यदेवा धृताशिश्च चलोचलः कपिलो जल्पको वादी दत्तो हैहय संगराट् वसिष्ठो वामदेवश्च सप्तर्षि प्रवरो भृगुः जमदग्न्यो महावीर क्षत्रियान्तकरो ऋषिः हिरण्यकशिपुश्चैव हिरण्याक्षो हरप्रियः अगस्तिपुलहो दक्ष पौलत्स्यो रावणो घटः देवारिस्तापसस्तापि विभीषण हरिप्रियः तेजस्वी तेजदस्तेजे ईशो राजपतिर्नरः
पति प्रभु दाशरथी राघवो रामो रघुवंश विवर्धनः सीतापति पति श्रीमान् ब्रह्मण्यो भक्तवत्सलः सन्नद्धः कवची खड्गी चीरवासा दिगंबरः किरीटी कुडपी चापी शङ्खचक्री गदाधरः कौसल्यानन्दनोदारो भूमिशायी गुहप्रियः सौमित्रो भरतो बाल शत्रुघ्नो भरताग्रजः लक्ष्मणः परवीरघ्न श्रीसहाय कपीश्वरः हनुमानुक्षराजश्च सुग्रीवो वालिनाशनः दूतप्रियो दूतकारी यङ्गदो गदताम्बरः वनध्वंसी वनिवेगो वानरध्वजलाङ्गुली रविदंष्टि च लङ्काः हाहाकारो वरप्रदः भवसेतुर्महासेतुर्बद्धसेतुरमेश्वरः जानकी वल्लभाकामी किरीटी कुण्डलीखगी पुण्डरीकविशालाक्षो महाबाहुर्घनाकृतिः चञ्चलश्चपलकामी वामी वामाङ्गवत्सलः श्रीप्रिय श्रीपरश्रवण श्रियो वामाङ्गवासकः जितवैरी जितकामो जितक्रोधो जितेन्द्रियः शान्तो दान्तो दयारामो एकश्रीव्रतधारकः सात्विकः सत्त्वसंस्थानो मदः क्रोधः खरः बहुराक्षससंविता सर्वराक्षसनाशकृत रावणारिरणक्षुद्र दशमस्तकच्छेदकः राज्यकरी यज्ञकारी दाता भोक्ता तपोधनः अयोध्याधिपति कान्तो वैकुण्ठो कुण्ठविग्रहः सत्यव्रतो व्रतिशूरस्तपि सत्यफलप्रदः सर्वसाक्षी सर्वगश्च सर्वप्राणहरो व्ययः प्राणश्चाथाप्यपानश्च व्यानोदानसमानकः नागः कृकलकूर्मश्च देवदत्तो धनञ्जयः सर्वप्राणविदो व्यापी योगधारकधारकः तत्त्ववित्तत्त्वदस्तत्त्वी सर्वतत्त्वविशारदः ध्यानस्थो ध्यानशाली च मनस्वी योगवित्तमः ब्रह्मज्ञो ब्रह्मदो ब्रह्म ज्ञाता च ब्रह्मसम्भवः आध्यात्मविद्विदो दीपो ज्योतिरूपो निरञ्जनः ज्ञानदो ज्ञानः ज्ञानी गुरुशिष्योपदेशकः सुशिष्य शिक्षितशाली शिष्यशिक्षा विशारदः मन्त्रदो मन्त्रः मन्त्री तन्त्री तन्त्रजनप्रियः सन्मन्त्रो मन्त्रविन्मन्त्री यन्त्रमन्त्रैकभञ्जनः मारणो मोहनो मोहि स्तम्भोच्चाटनकृत्कलः बहुमायो विमायश्च महामाया विमोहकः मोक्षदो बन्धको बन्दी यकर्षण विकर्षणः ह्रीङ्कारो बीजरूपी च क्लीङ्कारा कीलकाधिपः।